ॐ अथ द्वितीयोऽध्यायः। ॐ मध्यमचरित्रस्य विष्णुः ऋषिः महालक्ष्मीर्देवता उष्णिच्छन्दः शाकम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदः स्वरूपं श्रीमहालक्ष्मीर्प्रीत्यर्थं मध्यमचरित्रजपे पाठे च विनियोगः। ध्यानम् अच्छस्रगपरुषुं गदेशकुलिशं पद्मं धनुस्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नाननां सेवे शैरभमर्दिनीमिह लक्ष्मीं सरोजस्थिताम्। ॐ ह्रीं ऋषिरुवाच देवासुरमभूद्युद्धं पूर्णमब्धशतं पुरा महिषे सुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवानिन्द्रो भून्महिषासुरः। ततः पराजिता देवा पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यथावृत्तं तयोस्तद्वन् महिषासुरचेष्टितं त्रिदशाः कथयामासुर्देवाभिभवविस्तरम् सूर्येन्द्राग्निनिलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् सा स्वयमेवाधितिष्ठति। स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना। एतद्वः कथितं सर्वं ममरारिविचेष्टितं शरणं वः प्रपन्नास्मो वदस्तस्य विचिन्त्यताम्। इत्थं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटीकुटिलाननौ ततोऽतिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैक्यं समगक्षत। अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेवशरीरजम् एकस्थं तदभून्नारी व्याप्तलोकत्रयं त्विषां यदभूच्छाम्भवं तेजस्तेना जायत तन्मुखम् याम्येन चाभवन् केशां बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत् वारुणेन च जङ्घोरु नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योऽर्कतेजसा वसूनां च कराङ्गुल्यः कौवेरेण च नासिका तस्यास्तु दन्ताः सम्भूता प्राजापत्येन तेजसा नयनत्रतयं जज्ञे तथा पावकतेजसा भ्रुवौ च सन्ध्ययोस्तेजः श्रवणावनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवां ततः समस्तदेवानां तेजोराशिसमुद्भवां तां विलोक्य मुदं प्रापु रमरा महिषार्दिताः शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुधी वज्रमिन्द्रः समुत्पाद्य कुलिशाद्दमराधिपः
ददौ तस्ये सहस्राक्षो घण्टामेरावताद्गजात् कालदण्डाद्यमो दण्डम् पासं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्मा कमण्डलुम् समस्तरोमकूपेषु निजरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गम् तस्याश्चर्म च निर्मलम् क्षीरोदश्चामलं हार मजरे च तथाम्बरे चूडामणिं तथा दिव्यम् कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रम् केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वग्रेवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्ये परशुं चातिनिर्मलम् अस्त्राण्यनेकरूपाणि तथा वेद्यं च दंशनम् अम्लानपङ्कजां मालां शिरस्यूरसि चापरम् अददज्जलधिस्तस्यै पङ्कजं चातिशोभनम् हिंवानवाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितं नागहारं ददौ तस्ये धत्ते यः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चैः साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नमापूरितं नभा अमायतातिमहता प्रतिशब्दो महानभूत् चुक्षुभूषकलालोका समुद्राश्च च कम्पिरे चचालवसुधा चेलुः सकलाश्च महीधरा जयेति देवाश्च मुदा तामूचुः सिंहवाहिनीम् तुष्टपुरमुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धा किल सैन्यास्ते समुत्तस्थुरुदायुधा आह किमेतदिति क्रोधा दाभास्य महिषासुरः अभ्यदावत तं शब्दं मशेषैरसुरैर्वृतः स ददर्श ततो देवीं व्याप्तलोकत्रयां तुषां पादाक्रान्त्या नतभुवं किरीटोल्लिखिताम्बरां क्षोभिता शेषपातालां धनुर्जानिस्वनेन ताम् दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां ततः प्रवृते युद्धं तया देव्या सुरद्विषां शस्त्रास्त्रैर्बहुधा मुक्तैरादीपितदिगन्तरं महिषासुरसेनानीश्चिच्छुराख्यो महासुरः युयुधे चामरश्चान्यैश्चतुरङ्गबलान्वितः रथानामयुतैः षड्भिरुदग्राख्यो महासुरः अयुध्यतायुतानां च सहस्रेण महाहनुः पञ्चाशद्भिश्च न्यूतैरसिलो महासुरः अयुतानां शतैः षड्भिर्वास्कलो युयुधे रणे गजवाजी सहस्रोघैरनेकैः परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन्न युध्यत बिडालाख्यो युतानां च पञ्चाशद्भिरथायुतैः युधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतुषो रथनागहैर्वृता युयुधु संयुगे देव्या स तत्र महासुरा कोटिकोटिसहस्रेस्तु रथानां दन्तिनां तथा हयानां चावृतो युद्धे तत्राभून्महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधु संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चिच्छुपु शक्तिः केचित् पाशास्तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो दुतटो देव्या वाहनकेसरी चचारासुरसैन्येषु वनेष्विभूताशनः निःश्वासान् मुमुचेयाश्च युध्यमाना रणेऽम्बिका
तयेव सद्यः सम्भूता गणाः शतसहस्रशः युयुधुस्ते परशुभिर्भिन्दिपालासि पट्टिसैः नाशयन्तो सुरगणान् देवी सत्युपबृंहिता अबाधयन्त पटहान् गणाः शङ्खास्तथा परे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजघान् महासुरान् पातयामास चैवान्यान् घण्टास्वान् विमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यान् कर्षयत् केचिद्विदा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे विपोथितानि पातेन गदया भुवि सेरते वेमुश्च केचिद्रुधिरं मुसलेन वृषं हता केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसि निरन्तरा सरोघेण कृताः केचिद्दृणाजिरे सेनानुकारिणः प्राणान् मुचुस्त्रीदशार्दनः केशाश्चिद्बाहवश्छिन्नाश्छिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषामन्ये मध्ये विदारिता विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यां महासुरः एकबाहवश्च चरणः केचिद्देव्या द्विधाकृता छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिता कबन्धा युयुधुर्देव्या गृहीतपरमायुधा ननृतुश्चापरे तत्र युद्धे तूर्यलयाश्रिता कबन्धाश्चिन्नशिरसा खड्गशक्तिष्निपाणयः तिष्ठतिष्ठेति भासन्तो देवी मन्ये महासुरा पातितैरथनागाश्वैरसुरश्च वसुन्धरा अगम्यासा भवत्तत्र यत्राभूत्समहारणः शोणितोघा महानद्यः सद्यस्तत्र प्रशुश्रुभु मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्येषयं यथा वह्निस्तृणदारु महाचयं स च सिंहो महानादमुत्सृजन् धृतकेशरः शरीरेभ्यो मरारीणामसूनिव विचिन्वति देव्या गणैस्यतैस्तत्र कृतं युद्धं महासुरैः यथेषां तु सुरदेवाः पुष्पवृष्टिमुचो दिवि ओम जय जय श्री मार्कंडे पुराणे सावर्णिके मनवंतरे देवी माहात्म्ये महिषासुरसैन्य वधो नाम द्वितीयः श्रीजगदम्बार्पणमस्तु।